ओम श्री गणेशाय नमः। अथ श्री शिवगौरी स्तोत्र। श्रीनिपाश पुष्प शर पुंड्र चापके कर पंकजे कलित भक्त वांछिता तरुणारुणारुण तनुं त्रिलोचना ललितां भजे ललित चंद्र चूलिकां ललिता विभूषित निजांग मूर्तये ललितेषु चाप श्रीनिपाश पाणये उदयारुणद्युतिमुसे दयाजुषे मदनेश्वराय महते नमो नमः। अंचत पंच शिखोंच मंच निकटे चक्रासनाध्यासिनी सौंदर्यस्य महिं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणांचितकरां पूग प्रमाणस्तनीं बालां श्रीललितांबिका दुहितरं लीला समुद्रां भजे चिंतामणिग्रहवरांचित शक्ति चक्र रक्षाकरं कलित कुंकुम रक्तवर्णं सौंदर्य राशि वपुसं दशवर्ष देश्यं वंदे कुमार मदनेश्वरमिन्दुमौलिम् अपराजित नामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरे सपत्नान् अधिरुह्य जपारुणं तुरंगं करपदमाञ्चितवेत्रपाशशक्तिः परिभूत विपक्ष पक्ष कोव्या दरुणाभः परमेश्वरे सहायः रक्तां चित्रवसनां नवचंद्रचूडा मन्न प्रदान निरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकला भरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीं उदञ्चिता कुञ्चित वामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे जटा निबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुं आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलित सर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय।
श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरवारुकमिव पातु मां पार्वतीपतिः वन्दनादुर्युग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारेशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भोज्यपत्रे तु य इदं व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्च चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीनिपाशपुष्पशरपुण्ड्रचापके करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषित निजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसे दयाजुषे मदनेश्वराय महते नमो नमः अंचत पंचशिखोंच मंच निकटे चक्रासनाध्यासिनी सौन्दर्यस्य महिं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमालिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता
परिभूयात् परमेश्वरे सपत्नान् अधिरुह्य जपारुणं तुरंगं करपदमाञ्चितवेत्र पाशशक्तिः परिभूत विपक्ष पक्षको व्या दरुणाभः परमेश्वरे सहायः रक्तां विचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवं दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरवारुकमिव पातु मां पार्वतीपतिः वन्दनादुर्युग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारेशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्त्वपुरुषो भुवि
श्रीकंठ शयने पातु भोजने नीललोहितः गमने त्र्यंबकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युंजयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यं आयुरारोग्यदायक त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भोज्यपत्रे तु य इदं वे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्च चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीनिपाशपुष्पशरपुण्ड्रचापके करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषित निजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसे दयाजुषे मदनेश्वराय महते नमो नमः अंचत पंचशिखोंच मंच निकटे चक्रासनाध्यासिनीं सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरे सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको दरुणाभः परमेश्वरे सहायः रक्तांगचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपास हृदयं रुचौ जपवटाभिरामं करे
जटा निबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलित सर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहि सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरवारुकमिव पातु मां पार्वतीपतिः वन्दनादुर्युग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारेशो वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु य इदं वे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्च चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीनिपाशपुष्पशरपुण्ड्रचापके करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषित निजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसे दयाजुषे
मदनेश्वराय महते नमो नमः। अंचत पंचशिखोंच मंच निकटे चक्रासनाध्यासिनी सौंदर्यस्य महिं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणांचितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे। चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्। अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरे सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको दरुणाभः परमेश्वरे सहायः। रक्तांगचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः। अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः। बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये। कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने। जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम्। दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरम्। भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम्। एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत। तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन्। मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं
जठरं पुष्टिवर्धनं नाभिमुरवारुकमिव पातु मां पार्वतीपतिः वन्दनादुर्युग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारेषु वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अंतरिक्षे वामदेवः पायात्तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भोज्यपत्रे तु य इदं वे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्च चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीनिपाशपुष्पशरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषित निजाङ्गमूर्तये ललितेषु चापसृणिपाशपाणये उदयारुणद्युतिमुसे दयाजुषे मदनेश्वराय महते नमो नमः अंचत पंचशिखोंच मंच निकटे चक्रासनाध्यासिनी सौन्दर्यस्य महिं नवाब्दवयसं गौरीं कुलालापिनीं माला पुष्पसृणी गुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरां लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमालिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरे सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपदमाञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको दरुणाभः परमेश्वरे सहायः रक्तांगचित्रवसनां नवचन्द्रचूडा मन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुशकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीं
उदञ्चिता कुञ्चितवाम पादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदाने अनुरक्तकरां नवेन्दुचूडा मखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवलकलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तमिन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवमवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्व गुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्रीमहामृत्युञ्जय कवच श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतन् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्टे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुरवारुकमिव पातु मां पार्वतीपतिः वन्दनादुर्युग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताच्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसव मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारेषु वायव्यां पातु शङ्करः कपर्दी पातु कौबेर्या मैशान्यामीश्वरोऽवतु ईशानः सलिलेपाय दघोरः पातु कानने अन्तरिक्षे वामदेवः पायात्तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायक त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भोज्यपत्रे तु य इदं वे व्यधारयेत् तं दृष्ट्वैव पलायन्ते
भूतप्रेतपिशाचकाः डाकिन्यश्च चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन।